आदौ ब्रह्मा मध्ये विष्णुः अन्ते देवः सदाशिवः। मूर्तित्रयस्वरूपाय तेषामेवानुकम्पार्थम्। अहमज्ञानजन्तमः। अहमज्ञानजन्तमः। नाशयाम्यात्मभावस्थो। नाशयाम्यात्मभावस्थो। ज्ञानदीपेन भास्वता। ज्ञानदीपेन भास्वता। तेषामेवानुकम्पार्थमहमज्ञानजन्तमः। तेषामेवानुकम्पार्थमहमज्ञानजन्तमः। नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वता। नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वता। तेषामेवानुकम्पार्थमहमज्ञानजन्तमः। नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वता। तेषामेवानुकम्पार्थमहमज्ञानजन्तमः। नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वता। अर्जुन उवाच। अर्जुन उवाच। परं ब्रह्म परं धाम। परं ब्रह्म परं धाम। पवित्रं परमं भवान्। पवित्रं परमं भवान्। पुरुषं शाश्वतं दिव्यम्। पुरुषं शाश्वतं दिव्यम्। आदिदेवमजं विभुम्। आदिदेवमजं विभुम्। परं ब्रह्म परं धाम पवित्रं परमं भवान्। परं ब्रह्म परं धाम पवित्रं परमं भवान्। पुरुषं शाश्वतं दिव्यमादिदेवमजं विभुम्। पुरुषं शाश्वतं दिव्यमादिदेवमजं विभुम्। परं ब्रह्म परं धाम पवित्रं परमं भवान्। पुरुषं शाश्वतं दिव्यमादिदेवमजं विभुम्। परं ब्रह्म परं धाम पवित्रं परमं भवान्। पुरुषं शाश्वतं दिव्यमादिदेवमजं विभुम्। आहुस्त्वा ऋषयः सर्वे। आहुस्त्वा ऋषयः सर्वे। देवर्षिर्नारदस्तथा। देवर्षिर्नारदस्तथा। असितो देवलो व्यासः। असितो देवलो व्यासः। स्वयं चैव ब्रवीषि मे। स्वयं चैव ब्रवीषि मे। आहुस्त्वा ऋषयः सर्वे देवर्षिर्नारदस्तथा। आहुस्त्वा ऋषयः सर्वे देवर्षिर्नारदस्तथा। असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे। असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे। आहुस्त्वा ऋषयः सर्वे देवर्षिर्नारदस्तथा। असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे। आहुस्त्वा ऋषयः सर्वे देवर्षिर्नारदस्तथा। असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे। सर्वमेतदृतं मन्ये। सर्वमेतदृतं मन्ये। यन्मां वदसि केशव। यन्मां वदसि केशव। न हि ते भगवन् व्यक्तिम्। न हि ते भगवन् व्यक्तिम्। विदुर्देवा न दानवाः। विदुर्देवा न दानवाः। सर्वमेतदृतं मन्ये यन्मां वदसि केशव। सर्वमेतदृतं मन्ये यन्मां वदसि केशव। न हि ते भगवन् व्यक्तिं विदुर्देवा न दानवाः। न हि ते भगवन् व्यक्तिं विदुर्देवा न दानवाः। सर्वमेतदृतं मन्ये यन्मां वदसि केशव। न हि ते भगवन् व्यक्तिं विदुर्देवा न दानवाः। सर्वमेतदृतं मन्ये यन्मां वदसि केशव। न हि ते भगवन् व्यक्तिं विदुर्देवा न दानवाः। स्वयमेवात्मनात्मानम् स्वयमेवात्मनात्मानम् वेत्तत्वं पुरुषोत्तम। वेत्तत्वं पुरुषोत्तम। भूतभावन भूतेश। भूतभावन भूतेश। देवदेव जगत्पते। देवदेव जगत्पते। स्वयमेवात्मनात्मानं वेत्थत्वं पुरुषोत्तम। स्वयमेवात्मनात्मानं वेत्थत्वं पुरुषोत्तम। भूतभावन भूतेश देवदेव जगत्पते। भूतभावन भूतेश देवदेव जगत्पते। स्वयमेवात्मनात्मानं वेत्थत्वं पुरुषोत्तम। भूतभावन भूतेश देवदेव जगत्पते। स्वयमेवात्मनात्मानं वेत्थत्वं पुरुषोत्तम। भूतभावन भूतेश देवदेव जगत्पते। वक्तुमर्हस्य शेषेण। वक्तुमर्हस्य शेषेण। दिव्या ह्यात्मविभूतयः। दिव्या ह्यात्मविभूतयः। याभिर्विभूतिभिर्लोकान्। याभिर्विभूतिभिर्लोकान्। इमां त्वं व्याप्य तिष्ठसि। इमां त्वं व्याप्य तिष्ठसि। वक्तुमर्हस्य शेषेण दिव्या ह्यात्मविभूतयः। वक्तुमर्हस्य शेषेण दिव्या ह्यात्मविभूतयः। याभिर्विभूतिभिर्लोकानिमां त्वं व्याप्य तिष्ठसि।